स्तुतिपठने चञ्चल सेव्यमान रतना सिंहासनस्थं सतदलकमले भावये चक्रायुधं नीलाचलनिवासाय नित्याय परमात्मने बलभद्र सुभद्राय जगन्नाथाय ते नमो भूर्भुवः जगन्नाथाय चतुर्धामते नागश्य श्रीमं श्री हिमांशु स्वधर्मपत्नी नमोन्दे स्वधर्मपत्नी नमयन्ते वरुणे पुत्रपत्ना प्रदीप्त वीरवरुण दीप्तिरेखवरुणे नागस्य पुत्रपत्ना श्रीनिवासदासस्य सुधर्मपत्नी मधुस्मितदासीनावरदम्पत्यु मनुष्यमाणादरवाग्रामनिवासिन सर्वेषां आबालवृद्धवनितानां ग्रामवासीनां ग्रामस्य चौरभय शत्रुभय अग्निभय महामारिभय दुर्भिक्षभय नानाजनीय वस्तुभय निवारणार्थे एतदखिलभाविजगद्भारते श्री श्री जगन्नाथादि चतुर्धामूर्तिदेवस्य विग्रह प्रतिष्ठाकरणमदङ्गदयाहूत पुण्णाहुते दिवसस्य इदम् एकादशष्ट दीपं जगन्नाथात् चतुर्धामूर्तिदेवस्य चरणारविन्दयुगले प्रातः जय। हरी बोला। दीपं ज्योति हरत पाप दीपं ज्योति नमस्तुते। सुख संपद शत्रु वृद्धि विनाशाय दीपराज नमस्कार नमः। दीपं ज्योति हरत पाप अग्निदेवं पूजादेवमस्तुते अग्निं जवारुणजगते छागो परिस्थितजग।